मम विषयः दर्शनमाला आधारेण श्रीनारायणगुरोः भक्तिदर्शनसमीक्षा। श्रीनारायणगुरुः स्वीयम् आत्मदर्शनं साम्प्रदायिकपथेनैव दर्शनमालायां सुष्ठुं विवृणोतीति सुविदितम्। न एषा कृतिः आस्तिक-नास्तिकदर्शनानि क्रोडीकृत्य विरचिता, किन्तु तदव्ययमेकं ब्रह्मसत्यं बहुमुखवीक्षणैः प्रकाशयन्तीयं दशदर्शनकुसुमानि सम्यक् एकीकृत्य पुष्पदामेव भाति। अध्यारोपः, अपवादः, असत्यं, माया, भानं, कर्म, ज्ञानं, भक्ति, योगः, निर्वाणम् इति तानि दशदर्शनानि। दशभिरेभिः दर्शनैरुद्घटिता बालेयम्। सर्वाण्यपि स्वप्नदृश्यानि उपबोधमण्डलात् उद्भूतानि। तान्येव जागरितावस्थायां तत्र बोध एव विलीयन्ते। तथा ब्रह्मणि प्रतीतो अयं प्रपञ्चानुभवः तदभावे ब्रह्मण्येव निलीयते। एषा चिन्तागतिरेव दर्शनमालायाम्। अत्र उभयकोटि सम्मिलितः सत्यसाक्षात्कारः। दर्शनमालायाम् अष्टमं भवति भक्तिदर्शनम्। भक्तेः स्वरूपं, प्राधान्यं, भेदाश्च प्रकरणे अस्मिन् निरूप्यन्ते। प्रथमं तावत् आत्मनः नैरन्तर्येण ध्यानं भक्तिरित्युच्यते। शास्त्रेण गुरूपदेशेन च पारमार्थिकम् आत्मानं यो वेदि स महात्मा विषयेभ्य इन्द्रियाणि निवर्त्य विशुद्धेन अन्तःकरणेन नित्यं निर्विशेषम् आत्मानम् आनन्दघनं सर्वदैव अनुस्मरन्ति। अवस्थात्रयातीतस्य त्रिपुटीमतिक्रान्तस्य भक्तेः पारम्यं प्राप्तस्य किमपि कार्यं नैव विद्यन्ते। यथा भक्तिरात्मानुसाधनम् आत्मानन्दघनो यदा आत्मानमनुसन्धत्ते सदैवात्मविदात्मना। परश्लोके ब्रह्मानुसन्धानस्य भक्तितत्त्वं प्रतिपादयन्ति। आनन्दघनत्वं ब्रह्मणो लक्षणं विदितवतः पुरुषस्य ब्रह्मतादात्म्यं साक्षात्कर्तुमिव प्रयत्न उपपद्यते। नैरन्तर्येण आत्मनः ब्रह्माभिन्नतया क्रियमाणं ध्यानमेव भक्तिरिति निश्चेतुं शक्यते। अत्र आत्मनः ब्रह्माभिन्नत्वात् आत्मानुसन्धानस्य ब्रह्मानुसन्धानस्य च वस्तुतः नास्त्येव भेदः। अनन्तरम् आनन्दपरस्य ध्यानस्य भक्तिरिति व्यपदेशो बुधैः क्रियते इति उक्तम्। आनन्दमेव ध्यायन्ति सर्वे दुःखं न कश्चन यदानन्दपरं ध्यानं भक्तिरित्युपदेश्यते। अयमात्मा ब्रह्म इत्युपनिषदा आत्मनः पारमार्थिकं ब्रह्मभिन्नत्वं बोधितं भवति। एवम् आत्मानमेव ब्रह्मत्वेन यो वेत्ति स आत्मनः भिन्नतया न कमपि भजनविषयं करोति। आत्मभजनमेव भक्तिशब्दस्य मुख्यार्थः। अनन्तरश्लोकेषु भक्तस्य लक्षणं प्रतिपादयति। यथा आनन्द आत्मा ब्रह्मेति नामैदस्यैव तन्यते इति निश्चितधीः यस्य स भक्त इति विश्रुतः। आनन्दोऽहमहं ब्रह्म आत्माहमस्मीति रूपतः भावना सततं यस्य स भक्त इति विश्रुतः। तत्र आनन्दः आत्मा ब्रह्म इति नाम वस्तु सर्वस्यापि सन्निकृष्टतमं भवति इति यस्य महात्मनः समस्त वेदान्त अनुरूपणेन सुनिश्चिताः धीः सञ्जाता स एव भक्ति इति ख्यातिं लभते। अहम् आनन्दः अस्मि, अहं ब्रह्म अस्मि, अहम् आत्मा अस्ति इति रूपतः यस्य भावना सततं भवति स भक्तः इति प्रसिद्धमुपगतो भवति। पश्चात् भार्याः भर्तुः सुखाय भर्तरीं भजति इति प्रतीतिः भ्रमः भवति। भार्यया क्रियमाणं भर्तृभजने स्वसुखमुद्दिश्यैव भवति। तद्विधि भर्त्रा क्रियमाणं भार्यभजनमपि स्वसुखमुद्दिश्यैव भवति। पित्रा क्रियमाणं पुत्रसेवनमपि स्वसुखमुद्दिश्य भवति। पशूनां परिपालनमपि स्वामिना क्रियमाणं स्वसुखार्थमेव भवति। एवं सर्वेपि विषयेषु अवस्थितं स्वस्वरूपानन्दमेव भजति इति वस्तुतत्त्वं निकृष्टेन विचारेण निश्चेतुं शक्यम्। आनन्दः तावत् आत्मस्वरूपं। शास्त्रेण गुरूपदेशेन च स्व आत्मानन्दतत्त्वं गृहीतवता विवेकिना विषयाभिलाषेण चित्तविक्षेपो नैव सम्पद्यते। एवं विद्वान् कुत्रापि आत्मसुखं विना अपरं किञ्चित् न पश्यति। तस्य भक्तिः एव गरीयसी। पश्चात् पूज्येन अनुरागो भक्तिरिति पूज्येषु अनुरागो भक्तिरिति उच्यते। यथा लोकस्य पितरी स्वस्य गुरौ पितरी मातरी सत्यस्य स्थापयितरी तत्पथेनैव यातरी नियन्तरी निषिद्धस्य सर्वेषां हितकर्तरी यो अनुरागो भक्तिरत्र सा परा परमात्मनि।
अत्र लोकस्य सृष्टित्वेन कल्पिते ईश्वरे स्वगुरौ स्वपितरि स्वमातरि असत्येन अभिभूतं सत्यं प्रत्याहृत्य समुन्नते स्थाने यः स्थापितवान् तस्मिन् महात्मनि तद्दर्शितेन मार्गेणैव यो जीवितयात्रां विदधाति तस्मिन् महापुरुषे निषेधेभ्यः कर्मेभ्यः स्वप्रजां निवर्त्य यः पालयति तस्मिन् राजनि समस्तलोकहिताय प्रवर्तमाने सत्पुरुषे च यः अनुरागः सुविदितः सा भक्तिः भवति। अत्र परमात्मनि सा पराभक्तिः भवति। एवम् एकमानं लक्ष्यम् अङ्गीकृत्य कृतम् आनन्दात्मकं ध्यानं भक्तिरिति गुरुः निर्दिश्यते। तदा आनन्दः आत्मा ब्रह्म एतन्त्रयमेकमिति निश्चिता बुद्धिः भक्तेः स्वरूपमेव। अहम् आनन्दः अहं ब्रह्म अहमात्मा इति भावनापि भक्तेः सन्ततिरेव। किं बहुना दम्पत्याः सङ्गे भक्तिविशेष एव। तदुपरि सत्यदर्शिषु ऋषिषु पण्डितेषु साधुषु गुरुजनेषु च सम्भवन्ति चित्तवृत्तिरपि भक्तिरेव।